वयम् अनुमानप्रमाणं जानीमः। एकम् अनुमानं वदति, अप्पाकुट्टिरयं साधुः कुट्टित्वात् पप्पुकुट्टिवत् इति अनुमानप्रयोगं करोति। तत् यत्र यत्र कुट्टित्वं तत्र तत्र साधुत्वम् इति व्याप्तिं सः प्रदर्शयति। किन्तु अन्यः वदति, अस्य हेतोः पाम्बुकुट्टौ व्यभिचारः इति। पाम्बु इत्युक्ते मलयाळभाषायां सर्पः इति, कुट्टिः इत्युक्ते बालः। यः बालः सः साधु इति समीचीनं, किन्तु सर्पस्य बालः साधु न भवति इति तेन प्रतिपादिते सति एषः नूतनम् अनुमानम् एवं वदति, अप्पाकुट्टिः अयं साधुः पाम्बुकुट्टिभिन्नत्वे सति कुट्टित्वात् पप्पुकुट्टिवत् इति दृष्टान्तमपि वदति इति अनुमानस्य तत्र विशेषप्रयोगः।